त्रयस्त्रिंशः सर्गः। तारासान्त्ववचनम्। अथ प्रतिसमादिष्टो लक्ष्मणः परवीरः प्रविवेश गुहां रम्यां किष्किन्धां रामशासनात्। द्वारस्था हरयस्तत्र महाकाया महाबलाः बभोवुर्लक्ष्मणं दृष्ट्वा सर्वे प्राञ्जलयस्थिताः। निःश्वसन्तं तु तं दृष्ट्वा क्रुद्धं दशरथात्मजं बभोवुर्हर्यस्त्रस्ता न चैनं पर्यवारयन्। सतां रत्नमयीं श्रीमान् दिव्यां पुष्पितकाननां रम्यां रत्नसमाकीर्णां ददर्श महतीं गुहां हर्म्यप्रासादतसम्बाधां नानापण्योपशोभितां सर्वकालफलैर्वृक्षैः पुष्पितैरुपशोभितां देवगन्धर्वपत्रैश्च वानरैः कामरूपभिः दिव्यमाल्याम्बरधरैः शोभितां प्रियदर्शनैः चन्दनागुरुपद्मानां गन्धैः सुरभिगन्धितां मैरेयाणां मधूनां च सम्मोदितमहापथां विन्ध्यमेरुगिरिप्रख्यैः प्रासादैरुपशोभितां ददर्श गिरिनद्यश्च विमलास्तत्र राघवः अङ्गदस्य गृहं रम्यं मैन्दस्य द्विविधस्य च कवयस्य गवाक्षस्य गजस्य शरभस्य च विद्युन्मालेश्च सम्पातेः सूर्याक्षस्य हनूमतः वीरबाहोः सुबाहोश्च नलस्य च महात्मनः कुमुदस्य सुषेणस्य तारजाम्बवतोस्तथा दधिवक्त्रस्य नीलस्य सुपाटलसुनेत्रयोः एतेषां कपिमुख्यानां राजमार्गे महात्मनां ददर्श गृहमुख्यानि महासाराणि लक्ष्मणः पाण्डराभ्रप्रकाशानि दिव्यमाल्ययुतानि च प्रभूतधनधान्यानि स्त्रीरत्नैः शोभितानि च पाण्डरेण तु सालेन परिक्षिप्तं दुरासदं वानरेन्द्रगृहं रम्यं महेन्द्रसदनोपमम् शुक्लैः प्रासादशिखरैः कैलासशिखरोपमैः सर्वकालफलैर्वृक्षैः पुष्पितैरुपशोभितं महेन्द्रदत्तैः श्रीमद्भिः नीलजीमूतसन्निभैः दिव्यपुष्पैर्फलैर्वृक्षैः शीतच्छायैर्मनोहरैः हरिभिः संवृतद्वारं बलिभिः शस्त्रपाणिभिः दिव्यमाल्यावृतं शुभ्रं तप्तकाञ्चनतोरणं सुग्रीवस्य गृहं रम्यं प्रविवेश महाबलः अवार्यमाणः सौमित्रिः महाभ्रमिव भास्करः ससप्तकक्ष्या धर्मात्मा नानाजनसमाकुलाः प्रविश्य सुमुहुद्गुप्तं ददर्शान्तःपुरं महत् हैमराजतपर्यङ्कैर्बहुभिश्च वरासनैः महार्हस्तरणोपेतैस्तत्र तत्रोपशोभितं प्रविशन्नेव सततं शुश्राव मधुरस्वरं तन्त्रीगीतसमाकीर्णं समगीतपदाक्षरं बह्वीश्च विविधाकारा रूपयौवनगर्विताः स्त्रियः सुग्रीवभवने ददर्श च महाबलः दृष्ट्वाभिजनसम्पन्नाश्चित्रमाल्यकृतसृजः वरमाल्यकृतव्यग्राभूषणोत्तमभूषिताः नातृप्तान्नापि च व्यग्नान्नानुदात्तपरिच्छदान् सुग्रीवानुचरांश्चापि लक्षयामास लक्ष्मणः कूजितन्नूपुराणाञ्च काञ्चीनान्निनदन् तथा सनिशम्य ततः श्रीमान् सौमित्रिर्लज्जितोऽभवत् रूपवेगप्रकुपितः श्रुत्वा चाभरणस्वनं चकारज्यास्वनं वीरो दिशः शब्देन पूरयन् चारित्रेण च महाबाहो अपकृष्टः स लक्ष्मणः तस्थावेकान्तमाश्रित्य रामशोकसमन्वितः तेन चापस्वनेनाथ सुग्रीवः प्लवगाधिपः विज्ञाय गमनं त्रस्तः सञ्चचालवरासनात् अङ्गदेन यथा मह्यं पुरस्तात् प्रतिवेदितं सौव्यक्तमेष सम्प्राप्तः सौमित्रिर्भ्रातृवत्सलः अङ्गदेन समाख्यातं ज्यास्वनेन च वानरः बुबुधे लक्ष्मणं प्राप्तं मुखं चास्य व्यशुष्यत ततस्तारां हरिश्रेष्ठः सुग्रीवः प्रियदर्शनाम् उवाच हितमव्यग्रस्तास सम्भ्रान्तमानसः किन्नु तत्कारणं सुब्रहो प्रकृत्या मृदुमानसः सरोष इव सम्प्राप्तो येनायं राघवानुजः किं पश्यसि कुमारस्य रोषस्थानमनिन्दिते न खल्वकारणे कोपमाहारेन्नरसत्तमः यदस्य कृतमस्माभिर्बुध्यसे किञ्चिदप्रियं तद्दृष्ट्वा सम्प्रधार्याशु क्षिप्रमर्हसि भाषितम् अथवा स्वयमेवैनं द्रष्टुमर्हसि भामिनी वचनैः सान्त्वयुक्तैश्च प्रसादयितुमर्हसि त्वद्दर्शन विशुद्धात्मा न स कोपं करिष्यति न हि स्त्रीषु महात्मानः क्वचित् कुर्वन्ति दारुणं त्वया सान्त्वैरुपक्रान्तं प्रसन्नेन्द्रियमानसं ततः कमलपत्राङ्क्षं द्रक्ष्यामह्यमरिन्दमं सा प्रस्खलन्ती मदविह्वलाक्षी प्रलम्बकाञ्ची गुणहेमसूत्रा सल्लक्ष्मणा लक्ष्मणसन्निधानं जगामतारा नमिताङ्गयष्टिः सतां समीक्ष्य हरीशपत्नीं तस्था उदासीनतया महात्मा अवान्मुखो भोन्मनुजेन्द्रपुत्रः स्त्रीसन्निकर्षाद्विनिवृत्तकोपः
सापानयोगाद्विनिवृत्तलज्जा दृष्टिप्रसादाच्च नरेन्द्रसूनोः उवाच तारा प्रणयप्रगल्भं वाक्यं महार्थं परिशान्तपूर्वं किङ्कोपमूलं मनुजेन्द्रपुत्रा कस्तेन सन्तिष्ठति वाङ्नदेशे कशुष्कवृक्षं वनमापदन्तं दवाग्निमासीदति निर्विशङ्कः स तस्या वचनं श्रुत्वा सान्त्वपूर्वमशङ्कितं भूयः प्रणयदृष्टार्थं लक्ष्मणो वाक्यमब्रवीत् किमयं कामवृत्तस्ते लुप्तधर्मार्थसङ्ग्रहः भर्ता भर्तृहिते युक्ते न चैनमवबुध्यसे न चिन्तयति राज्यार्थं नास्मात् शोकपरायणान् सामात्यापरिषत्तारे पानमेवोपसेवते स मासां चतुरः कृत्वा प्रमाणं प्लवगेश्वरः व्यतीतांस्तान्मदव्यग्रो विहारन्नावबुध्यते न हि धर्मार्थसिद्ध्यर्थं पानमेवं प्रशस्यते पानादत्तश्च धर्मश्च कामश्च परिहीयते धर्मलोपो महांस्तावत् कृते ह्यप्रतिकुर्वतः अर्थलोपश्च मित्रस्य नाशे गुणवतो महान् मित्रं ह्यर्थगुणश्रेष्ठं सत्यधर्मपरायणं तद्वयन्तु परित्यक्तं न तु धर्मे व्यवस्थितं तदेवं प्रस्तुते कार्ये कार्यमस्माभिरुत्तमं यत्कार्यं कार्यतत्त्वज्ञे तदुहा हर्तुमर्हसि सा तस्य धर्मार्थसमाधियुक्तं निशम्यमाख्यं मधुरस्वभावं तारागतार्थे मनुजेन्द्रकार्ये विश्वासयुक्तं तमुवाच भूयः न कोपकालः क्षितिपालपुत्र न चातिकोपः स्वजने विधेयः त्वदर्थकामस्य जनस्य तस्य प्रमादमप्यर्हसि वीरसोढुं कोपं कथं नाम गुणप्रकृष्टः कुमार कुर्यादपकृष्टतस्ते कस्तद्वितः कोपवशं हि गच्छेत् सत्त्वावरुद्धस्तपसः प्रसूतिः जानामि रोषं हरिवीरबन्धो जानामि कार्यस्य च कालसङ्गं जानामि कार्यं त्वयि यत्कृतं न तच्चापि जानामि यदत्र कार्यं तच्चापि जानामि यथा विषह्यं बलं नरश्रेष्ठशरीरजस्य जानामि यस्मिंश्च जनेव बद्धं कामेन सुग्रीवमसक्तमद्य न कामतन्त्रे तव बुद्धिरस्ति त्वं वै यथा मन्युवशं प्रपन्नः न देशकालो हि न चार्थधर्मावपेक्षते कामरतिर्मनुष्यः तं कामवृत्तं मम सन्निकृष्टं कामाभियोगाच्छ निवृत्तलज्जं क्षमस्व तावत् परवीरहन्तस्तद्भ्रातरं वानरवंशनाथं महर्षयो धर्मतपोभिकामाः कामानुकामाः प्रतिबद्धमोहाः अयं प्रकृत्या चपलं कपिस्तु कथन्न सज्जेत सुखेषु राजा इत्येवमुक्त्वा वचनं महार्थं सा वानरी लक्ष्मणमप्रमेयं पुनः सखेलं मदविह्वलं च भर्तुर्हितं वाक्यमिदं बभाषे उद्योगस्तु चिराज्ञप्तः सुग्रीवेण नरोत्तम कामस्यापि विधेयेन तवार्थप्रतिसाधने आगता हि महावीर्या हरयः कामरूपिणः कोटिशतसहस्राणि नानानगनिवासिनः तदा गच्छ महाबाहो चारित्रं रक्षितं त्वया अच्छलं मित्रभावेन सतां दारावलोकनं तारया चाभ्यनुज्ञातस्त्वरया चापि चोदितः प्रविवेश महाबाहो अभ्यन्तरमरिन्दमः ततः सुग्रीवमासीनं काञ्चने परमासने दिव्याभरणचित्राङ्गं दिव्यरूपं यशस्विनं दिव्यमाल्याम्बरधरं महेन्द्रमिव दुर्जयं दिव्याभरणमाल्याभिः प्रमदाभिः समावतं सौम्रब्धतराक्ताक्षो बभूवान्तकसन्निभः रुमान्तु वीरः परिरभ्यगाढं वरासनस्थो वरहेमवर्णः ददर्श सौमित्रिः मदीनसत्त्वं विशालनेत्रः सुविशालनेत्रम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे तारासान्त्ववचनं नाम त्रयस्त्रिंशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।